श्री शिव अष्टोत्तरशतनाम स्तोत्रम्। अष्टोत्तरशतं भूमौ स्थितं क्षेत्रं वदाम्यहं। कैवल्यशैले श्रीकण्ठ केदारो हिमवत्यपि। काशीपुर्यां विश्वनाथ श्रीशैले मल्लिकार्जुनः। प्रयागे नीलकण्ठेषु गयायां रुद्रनामकः। नीलकण्ठेश्वरः साक्षात् कालञ्जरपुरे शिवः। द्राक्षारामे तु भीमेशो मायूरे चाम्बिकेश्वरः। ब्रह्मावर्ते देवलिङ्गं प्रवासे शशिभूषणः। वृषध्वजाधिपः श्रीमान् श्वेतहस्ते पुरेश्वरः। गोकर्णेशस्तु गोकर्णे सोमेश सोमनाथके। श्रीरूपाख्ये त्यागराजो वेदे वेदपुरीश्वरः। भीमारामे तु भीमेशो मन्मथे कालिकेश्वरः। मथुरायां चौक्कनाथो मानसे माधवेश्वरः। श्रीवाञ्छके चम्पकेशः पञ्चवट्यां वटेश्वरः। गजारण्ये तु वैद्येशस्तीर्थाद्रौ तीर्थकेश्वरः। कुम्भकोणो तु कुम्भेशो लेपाक्षां पापनाशनः। कण्वपुर्यां तु कण्वेशो मध्ये मध्यार्जुनेश्वरः। हरिहरपुरे श्री शङ्करनारायणेश्वरः। विरञ्चिपुर्यां मार्गेश पञ्चनद्यां गिरीश्वरः। पम्पापुर्यां विरूपाक्ष सोमाद्रौ मल्लिकार्जुनः। त्रिमकुटे त्वगस्तेश सुब्रह्मण्ये हिपेश्वरः। महाबलेश्वरः साक्षान् महाबलशिलोच्चये। रविणा पूजितो दक्षिणावर्तेर्केश्वरः स्वयं। वेदारण्ये महापुण्ये वेदारण्येश्वराभिधः। मूर्तित्रयात्मकः सोम पुर्यां सोमेश्वराभिधः। अवन्त्यां रामलिङ्गेश काश्मीरे विजयेश्वरः। महानन्दीपुरे साक्षान् महानन्दीपुरेश्वरः। कोटितीर्थे तु कोटिषु वृद्धे वृद्धाचलेश्वरः। महापुण्ये तत्र ककुदगिरौ गङ्गाधरेश्वरः। चामराज्याख्यनगरे चामराजेश्वरः स्वयं। नन्दीश्वरो नन्दिगिरौ चण्डीषु बधिराचले। नञ्जुदण्डेषु गरपुरे शतशृङ्गे धिवेश्वरः। घनानन्दाचले सोमो नल्लूरे विमलेश्वरः। नीडानाथपुरे साक्षान् नीडानाथेश्वरः स्वयं। एकान्ते रामलिङ्गेशः श्रीनागे कुण्डलीश्वरः। श्रीकन्यायां त्रिभङ्गीशः उत्सङ्गे राघवेश्वरः। मत्स्यतीर्थे तु तीर्थेशः त्रिकूटे ताण्डवेश्वरः। प्रसन्नाख्यपुरी मार्ग सहायेषु वरप्रदः। गण्डक्यां शिवनाभस्तु श्रीपतौ श्रीपतीश्वरः। धर्मपुर्यां धर्मलिङ्गं कान्याकुब्जे कलाधर। वाणिग्रामे विरञ्चेषु नेपाले नकुलेश्वरः। मार्कण्डेयो जगन्नाथे स्वयंभूर्नर्मदातटे। धर्मस्थले मञ्जुनाथो व्यासेशस्तु त्रिरूपके। स्वर्णावत्यां कलिङ्गेषु निर्मले पन्नगेश्वरः। पुण्डरीके जैमिनीषु अयोध्यायां मधुरेश्वरः। सिद्धवट्यां तु सिद्धेश श्रीकूर्मे त्रिपुरान्तकः। मणिकुण्डलतीर्थे तु मणिमुक्तानदीश्वरः। वटाटव्यां कृत्तिवासास्त्रिवेण्यां सङ्गमेश्वरः। स्तननिताख्ये तु मल्लेश इन्द्रकीलेऽर्जुनेश्वरः। शेषाद्रौ कपिलेशस्तु पुष्पे पुष्पगिरीश्वरः। भुवनेशश्चत्रकूटे तु जिन्यां कालिकेश्वरः। ज्वालामुख्यां शूलटङ्को मङ्गल्यां सङ्गमेश्वरः। बृहतीशञ्जापुर्यां रामेषु वह्निपुष्करे। लङ्काद्वीपे तु मत्स्येश कूर्मेषु गन्धमादने। विन्ध्याचले वराहेषु नृसिंहं स्यादहोबिले। कुरुक्षेत्रे वामनेशस्ततः कपिलस्तीर्थके। तथा परशुरामेश शेतो रामेश्वराभिधः। साकेते बलरामेषु बौद्धेषु वारणावते। तत्त्वक्षेत्रे च कल्कीश कृष्णेश स्यान्महेन्द्रके। अष्टोत्तरशतं भूमौ स्थितं क्षेत्रं वदाम्यहं। कैवल्यशैले श्रीकण्ठ केदारो हिमवत्यपि। काशीपुर्यां विश्वनाथ श्रीशैले मल्लिकार्जुनः। प्रयागे नीलकण्ठेषु गयायां रुद्रनामकः। नीलकण्ठेश्वरः साक्षात् कालञ्जरपुरे शिवः। द्राक्षारामे तु भीमेशो मायूरे चाम्बिकेश्वरः।
ब्रह्मावर्ते देवलिङ्गं प्रवासी शशिभूषणः वृषध्वजाधिपः श्रीमान् श्वेतहस्ती पुरेश्वरः गोकर्णेशस्तु गोकर्णे सोमेश सोमनाथके श्रीरूपाख्ये त्यागराजो वेदे वेदपुरीश्वरः भीमारामे तु भीमेशो मन्मथे कालिकेश्वरः मथुरायां चोक्कनाथो मानसे माधवेश्वरः श्रीवाञ्छके चम्पकेशः पञ्चवट्यां वटेश्वरः गजारण्ये तु वैद्येशस्तीर्थाद्रौ तीर्थकेश्वरः कुम्भकोणो तु कुम्भेशो लेपाक्षां पापनाशनः कण्वपुर्यां तु कण्वेशो मध्ये मध्यार्जुनेश्वरः हरिहरपुरे श्री शङ्करनारायणेश्वरः विरञ्चिपुर्यां मार्गेश पञ्चनद्यां गिरीश्वरः पम्पापुर्यां विरूपाक्ष सोमाद्रौ मल्लिकार्जुनः त्रिमकुटे त्वगस्तेश सुब्रह्मण्ये हिपेश्वरः महाबलेश्वरः साक्षान् महाबलशिलोच्चये रविणा पूजितो दक्षिणा वर्तेर्केश्वरः स्वयं वेदारण्ये महापुण्ये वेदारण्येश्वराभिधः मूर्तित्रयात्मकः सोम पुर्यां सोमेश्वराभिधः अवन्त्यां रामलिङ्गेश काश्मीरे विजयेश्वरः महानन्दीपुरे साक्षान् महानन्दीपुरेश्वरः कोटितीर्थे तु कोटिषु वृद्धे वृद्धाचलेश्वरः महापुण्ये तत्र ककुदगिरौ गङ्गाधरेश्वरः चामराज्याख्यनगरे चामराजेश्वरः स्वयं नन्दीश्वरो नन्दिगिरौ चण्डीषु बधिराचले नञ्जुदण्डेषु गरपुरे शतशृङ्गे धिवेश्वरः घनानन्दाचले सोमो नल्लूरे विमलेश्वरः नीडानाथपुरे साक्षान् नीडानाथेश्वरः स्वयम् एकान्ते रामलिङ्गेशः श्रीनागे कुण्डलीश्वरः श्रीकन्यायां त्रिभङ्गीशः उत्सङ्गे राघवेश्वरः मत्स्यतीर्थे तु तीर्थेशः त्रिकूटे ताण्डवेश्वरः प्रसन्नाख्यपुरी मार्ग सहायेषु वरप्रदः गण्डक्यां शिवनाभस्तु श्रीपतौ श्रीपतीश्वरः धर्मपुर्यां धर्मलिङ्गं कान्याकुब्जे कलाधर वाणिग्रामे विरञ्चेषु नेपाले नकुलेश्वरः मार्कण्डेयो जगन्नाथे स्वयंभूर्नर्मदातटे धर्मस्थले मञ्जुनाथो व्यासे सस्तु त्रिरूपके स्वर्णावत्यां कलिङ्गेषु निर्मले पन्नगेश्वरः पुण्डरीके जैमिनीषु अयोध्यायां मधुरेश्वरः सिद्धवट्यां तु सिद्धेश श्रीकूर्मे त्रिपुरान्तकः मणिकुण्डलतीर्थे तु मणिमुक्तानदीश्वरः वटाटव्यां कृत्तिवासास् त्रिवेण्यां सङ्गमेश्वरः स्तनानिताख्ये तु मल्लेश इन्द्रकीलेऽर्जुनेश्वरः शेषाद्रौ कपिलेशस्तु पुष्पे पुष्पगिरीश्वरः भुवनेशश्चत्रकूटे तु जिन्यां कालिकेश्वरः ज्वालामुख्यां शूलटङ्को मङ्गल्यां सङ्गमेश्वरः बृहतीशजापुर्यां रामेषु वह्निपुष्करे लङ्काद्वीपे तु मत्स्येश कूर्मेषु गन्धमादने विन्ध्याचले वराहेषु नृसिंहं स्यादहोबिले कुरुक्षेत्रे वामनेशस् तथा कपिलस्तीर्थके तथा परशुरामेश सीतो रामेश्वराभिधः साकेते बलरामेषु बौद्धेषु वारणावते तत्त्वक्षेत्रे च कल्कीश कृष्णेश शान्महेन्द्रके अष्टोत्तरशतं भूमौ स्थितं क्षेत्रं वदाम्यहं कैवल्यशैले श्रीकण्ठः केदारो हिमवत्यपि काशीपुर्यां विश्वनाथ श्रीशैले मल्लिकार्जुनः प्रयागे नीलकण्ठेषु गयायां रुद्रनामकः नीलकण्ठेश्वरः साक्षात् कालञ्जरपुरे शिवः द्राक्षारामे तु भीमेशो मायूरे चाम्बिकेश्वरः ब्रह्मावर्ते देवलिङ्गं प्रवासी शशिभूषणः वृषध्वजाधिपः श्रीमान् श्वेतहस्ती पुरेश्वरः गोकर्णेशस्तु गोकर्णे सोमेश सोमनाथके श्रीरूपाख्ये त्यागराजो वेदे वेदपुरीश्वरः भीमारामे तु भीमेशो मन्मथे कालिकेश्वरः मथुरायां चोक्कनाथो मानसे माधवेश्वरः श्रीवाञ्छके चम्पकेशः पञ्चवट्यां वटेश्वरः
गजारण्ये तु वैद्येशास्तीर्थाद्रौ तीर्थकेश्वरः कुम्भकोणो तु कुम्भेषु लेपाक्षां पापनाशनः कण्वपुर्यां तु कण्वेषु मध्ये मध्यार्जुनेश्वरः हरिहरपुरी श्री शङ्करनारायणेश्वरः विरञ्चिपुर्यां मार्गेश पञ्चनद्यां गिरीश्वरः पम्पापुर्यां विरूपाक्ष सोमाद्रौ मल्लिकार्जुनः त्रिमकुटे त्वगस्तेश सुब्रह्मण्ये हिपेश्वरः महाबलेश्वरः साक्षान् महाबलशिलोच्चये रविणा पूजितो दक्षिणा वर्तेर्केश्वरः स्वयं वेदारण्ये महापुण्ये वेदारण्येश्वराभिधः मूर्तित्रयात्मकः सोम पुर्यां सोमेश्वराभिधः अवन्त्यां रामलिङ्गेश काश्मीरे विजयेश्वरः महानन्दीपुरे साक्षान् महानन्दीपुरेश्वरः कोटितीर्थे तु कोटिषु वृद्धे वृद्धाचलेश्वरः महापुण्ये तत्र ककुदद गिरौ गङ्गाधरेश्वरः चामराज्याख्यनगरे चामराजेश्वरः स्वयं नन्दीश्वरो नन्दिगिरौ चण्डीषु बधिराचले नञ्जुदण्डेषु गरपुरे शतशृङ्गे धिवेश्वरः घनानन्दाचले सोमो नल्लूरे विमलेश्वरः नीडानाथपुरे साक्षान् नीडानाथेश्वरः स्वयम् एकान्ते रामलिङ्गेशः श्रीनागे कुण्डलीश्वरः श्रीकन्यायां त्रिभङ्गीशः उत्सङ्गे राघवेश्वरः मत्स्यतीर्थे तु तीर्थेशः त्रिकूटे ताण्डवेश्वरः प्रसन्नाख्यपुरी मार्ग सहायेषु वरप्रदः गण्डक्यां शिवनाभस्तु श्रीपतौ श्रीपतीश्वरः धर्मपुर्यां धर्मलिङ्गं कान्याकुब्जे कलाधर वाणिग्रामे विरञ्चेषु नेपाले नकुलेश्वरः मार्कण्डेयो जगन्नाथे स्वयंभूर्नर्मदातटे धर्मस्थले मञ्जुनाथो व्यासे सस्तु त्रिरूपके स्वर्णावत्यां कलिङ्गेषु निर्मले पन्नगेश्वरः पुण्डरीके जैमिनीषु अयोध्यायां मधुरेश्वरः सिद्धवट्यां तु सिद्धेश श्रीकूर्मे त्रिपुरान्तकः मणिकुण्डलतीर्थे तु मणिमुक्तानदीश्वरः वटाटव्यां कृत्तिवासास् त्रिवेण्यां सङ्गमेश्वरः स्तनानिताख्ये तु मल्लेश इन्द्रकीलेऽर्जुनेश्वरः शेषाद्रौ कपिलेशस्तु पुष्पे पुष्पगिरीश्वरः भुवनेशश्चत्रकूटे तु जिन्यां कालिकेश्वरः ज्वालामुख्यां शूलटङ्को मङ्गल्यां सङ्गमेश्वरः बृहतीशजापुर्यां रामेषु वह्निपुष्करे लङ्काद्वीपे तु मत्स्येश कूर्मेषु गन्धमादने विन्ध्याचले वराहेषु नृसिंहं स्यादहोबिले कुरुक्षेत्रे वामनेशस् तथा कपिलस्तीर्थके तथा परशुरामेश सेतो रामेश्वराभिधः साकेते बलरामेषु बौद्धेषु वारणावते तत्त्वक्षेत्रे च कल्कीश कृष्णेश शान्महेन्द्रके अष्टोत्तरशतं भूमौ स्थितं क्षेत्रं वदाम्यहं कैवल्यशैले श्रीकण्ठः केदारो हिमवत्यपि काशीपुर्यां विश्वनाथ श्रीशैले मल्लिकार्जुनः प्रयागे नीलकण्ठेषु गयायां रुद्रनामकः नीलकण्ठेश्वरः साक्षात् कालञ्जरपुरे शिवः द्राक्षारामे तु भीमेषु मायूरे चाम्बिकेश्वरः ब्रह्मावर्ते देवलिङ्गं प्रवासे शशिभूषणः वृषध्वजाधिपः श्रीमान् श्वेतहस्ते पुरेश्वरः गोकर्णेशस्तु गोकर्णे सोमेश सोमनाथके श्रीरूपाख्ये त्यागराजो वेदे वेदपुरीश्वरः भीमारामे तु भीमेषु मन्मथे कालिकेश्वरः मथुरायां चोक्कनाथो मानसे माधवेश्वरः श्रीवाञ्छके चम्पकेशः पञ्चवट्यां वटेश्वरः गजारण्ये तु वैद्येशास्तीर्थाद्रौ तीर्थकेश्वरः कुम्भकोणो तु कुम्भेषु लेपाक्षां पापनाशनः कण्वपुर्यां तु कण्वेषु मध्ये मध्यार्जुनेश्वरः हरिहरपुरी श्री शङ्करनारायणेश्वरः विरञ्चिपुर्यां मार्गेश पञ्चनद्यां गिरीश्वरः पम्पापुर्यां विरूपाक्ष सोमाद्रौ मल्लिकार्जुनः त्रिमकुटे त्वगस्तेश सुब्रह्मण्ये हिपेश्वरः
महाबलेश्वरः साक्षान् महाबलशिलोच्चये रविणा पूजितो दक्षिणा वर्तेर्केश्वरः स्वयं वेदारण्ये महापुण्ये वेदारण्येश्वराभिधः मूर्तित्रयात्मकः सोम पुर्यां सोमेश्वराभिधः अवन्त्यां रामलिङ्गेश काश्मीरे विजयेश्वरः महानन्दीपुरे साक्षान् महानन्दीपुरेश्वरः कोटितीर्थे तु कोटिषु वृद्धे वृद्धाचलेश्वरः महापुण्ये तत्र ककुदद गिरौ गङ्गाधरेश्वरः चामराज्याख्यनगरे चामराजेश्वरः स्वयं नन्दीश्वरो नन्दिगिरौ चण्डीषु बधिराचले नञ्जुदण्डेषु गरपुरे शतशृङ्गे धिवेश्वरः घनानन्दाचले सोमो नल्लूरे विमलेश्वरः नीडानाथपुरे साक्षान् नीडानाथेश्वरः स्वयं एकान्ते रामलिङ्गेशः श्रीनागे कुण्डलीश्वरः श्रीकन्यायां त्रिभङ्गीशः उत्सङ्गे राघवेश्वरः मत्स्यतीर्थे तु तीर्थेशः त्रिकूटे ताण्डवेश्वरः प्रसन्नाख्यपुरी मार्ग सहायेषु वरप्रदः गण्डक्यां शिवनाभस्तु श्रीपतौ श्रीपतीश्वरः धर्मपुर्यां धर्मलिङ्गं कान्याकुब्जे कलाधर वाणिग्रामे विरञ्चेषु नेपाले नकुलेश्वरः मार्कण्डेयो जगन्नाथे स्वयंभूर्नर्मदातटे धर्मस्थले मञ्जुनाथो व्यासे सस्तु त्रिरूपके स्वर्णावत्यां कलिङ्गेषु निर्मले पन्नगेश्वरः पुण्डरीके जैमिनीषु अयोध्यायां मधुरेश्वरः सिद्धवट्यां तु सिद्धेश श्रीकूर्मे त्रिपुरान्तकः मणिकुण्डलतीर्थे तु मणिमुक्तानदीश्वरः वटाटव्यां कृत्तिवासास् त्रिवेण्यां सङ्गमेश्वरः स्तनानिताख्ये तु मल्लेश इन्द्रकीलेऽर्जुनेश्वरः शेषाद्रौ कपिलेशस्तु पुष्पे पुष्पगिरीश्वरः भुवनेशश्चत्रकूटे तु जिन्यां कालिकेश्वरः ज्वालामुख्यां शूलटङ्को मङ्गल्यां सङ्गमेश्वरः बृहतीशञ्जापुर्यां रामेषु वह्निपुष्करे लङ्काद्वीपे तु मत्स्येश कूर्मेषु गन्धमादने विन्ध्याचले वराहेषु नृसिंहं स्यादहोबिले कुरुक्षेत्रे वामनेशस् तथा कपिलस्तीर्थके तथा परशुरामेश सेतो रामेश्वराभिधः साकेते बलरामेषु बौद्धेषु वारणावते तत्त्वक्षेत्रे च कल्कीश कृष्णेश स्यान्महेन्द्रके।